Bisschen Karotten oder so. Mhm. अच्छा, ये उनमें डाल दिया। हाँ, उनमें सब डाल दिया, पंचामृत सब डाला कि अलग से। ठीक। ओके, चलिए। हाँ, लेकिन बस खाना। असल में पूजवा जेकर बा ना, ये कौनो नियम में बंधा नहीं है। ये ऐसा ऐसा। स्टार्ट। शांति अंतरिक्षं शांति पृथिवी शांति आप शांति औषधयः शांति वनस्पतयः शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं न पशुभ्यः। लक्ष्मीपते तेऽङ्घ्रियुगः स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषां इन्दीवरश्यामो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपास्ते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकल कल्याणं भाजनं यत्र जायते पुरुषं तं नित्यं व्रजामि शरणं हरिं। सर्वेषु आरम्भकार्येषु श्री भुवनेश्वरा देवा सन्तु न सिद्धिं ग्रहमोषां जनार्दनः। विश्वेशै नमः। हाथ उठाओ, उसे चुटकी से उठाओ। ये हमने दिशा में हरि ओम माम विष्णु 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 श्रीमद् भगवतो महापुरुष। श्रवण नक्षत्रे मकर राशि स्थित चंद्रे कुंभ राशि स्थित लक्ष्मी चिर काल सन रक्षणार्थम सकल इच्छित कामना सिद्धि अर्थम आयु आरोग्य ऐश्वर्य अभिवृद्धि अर्थम धन धान्य पुत्र पौत्रादि समृद्धि अर्थम विशेषतः भगवत प्रीति अर्थम अद्य मम भार्यायाम, इनका नाम ले ले, अंकी देवी, हाँ जो भी हो नाम ले ले। सोमवार व्रत उद्यापन हेतुस्थ श्री सत्य नारायण देवस्य पूजन कथा श्रवणार्थम कर्म करिष्ये। तदम गतेन कार्यस्य निर्विघ्नता सिद्धि अर्थम। हरि ओम मां गणानां ता गणपतिं गवामहे प्रियाणां ता प्रियपतिं गवामहे निधीनां ता निधिपतिं गवामि। मिखाण मिखाण सर्वलोकं मयि हेमां कन्यां गौरी वरदां शङ्कर प्रियां लम्बोदरस्य जननी गौरी आवाहयम्। ॐ मा गौरीम् आवाहयामि स्थापयामि पूजयामि च। मम ते सर्वानुकूला ग्रहादित्यात्मो ग्रहादेवताभ्यो नमः आवाहयामि स्थापयामि पूजयामि च गौरी तुष्टियात्मना कुलदेवता गणेशेनादिकाय पूजा सुकोट कोटसमाधिकाय आवाहयामि स्थापयामि पूजयामि च। ओम कलशस्य मुखे विष्णु कंठे रुक्षमास्ते मूले तु स्थिते ब्रह्मा मध्ये मात् गणेशुता कुक्षौ कुसागरे सर्वे शब्दीका वसुंधरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वण अंगस्य सहिता सर्वे कलशेषु समासिता गायत्री सावित्री शांति पुष्करी छायां कुदेव पूजार्थ नमो नमस्ते स्फटिकप्रभाय सुचेताराय सुमंगलाय सुभाषाय खासनाय जलादिनाथाय नमो नमस्ते। ओम अपां पतये वरुणाय नमः। वरुणं ससंगं सशक्तिं सायुधं स परिवारं इह गच्छ इह तिष्ठ भो वरुण देवताभ्यो नमः सुप्रतिष्ठिते वरदे भवेताम्। पापात्मनां कृतधियां श्रद्धाशतां कुलजन प्रभवस्य लज्जा तां तां नतास्म परिपालय देवी विश्वम्। ओम महालक्ष्मी जय विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। मां महालक्ष्मी नमः ध्याय ध्यानं समर्पयामि। बैठ जाओ। पांचजन्य प्रोच्य तमीमहे मयाग्यम् उपयामगीतो शून्य वचसे देव निरुग्ने त्वावचसे शङ्खं चन्द्रार्कदैवतं मध्ये वरुणदैवतं विद्यादग्रे गङ्गा सरस्वतीं त्रैलोक्ये यानि तीर्थानि वासुदेवस्य च ज्ञा शङ्खे तिष्ठन्ति दीपेन्द्र तस्मां शङ्खं प्रभूजये शङ्खस्य देवताभ्यो नमः। पक्षोस्त्रोत्मात्मा छन्द्या संज्ञान युगुंसीनां साम ते तनुर्मा देव्यं यज्ञा यज्ञं पुक्षतृष्णया सफा सुपर्णो सुगर्त्मान् विपतः आगमार्थं तु देवतानां गमनार्थूत राक्षसां कुर्वे घण्टारो तस्मात् देवता आह्लादकारकः। चलो उनका ध्यान देते बाएं हाथ रखो। ओम मनोजितिर्जुखतामाञ्जस्य बृहस्पतिर्यज्ञमिमन्तनोतरिक्तं यज्ञगुङ्गशमिमं दधातु विश्वे देवाशय्यमादयन्ता। ओम प्रतिष्ठ ओम अस्य प्राणाप्रतिष्ठन्दोऽस्य प्राणाचन्त्यस्य देवत्मचायमामिहेति कश्चन गणेश गौरी आदि सर्वेभ्यो आवाहि देवताभ्यो नमः सुप्रतिष्ठिते वरदे भवेताम्। ये 5 बार जल गया यहाँ पे। हाँ ओम गणेशाम्बिकाभ्यां नमः आवाहि सर्वेभ्यो देवेभ्यो नमः पाद्योः पाद्यं हस्तोर्धं मुखे आचमनीयं स्नानीयं पुनराचमनीयं जलं समर्पयामि। संप्राणां लज्जायां रक्षणं परं देहालङ्करणं वस्त्रमतः शान्तिं प्रेक्ष मे। गणेशाम्बिकाभ्यां नमः आवाहि सर्वेभ्यो देवेभ्यो नमः वस्त्रोपवस्त्रं समर्पयामि। सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। गणेशाम्बिकाभ्यां नमः वाहि सर्वेभ्यो देवेभ्यो नमः यज्ञोपवीतं समर्पयामि। एक यह सुपारी के जो यह तरफ पर, एक नवग्रह पर, एक कलश पर। एक कलश के ऊपर यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। सुरश्रेष्ठ चंदनं प्रगृहीतां श्री गणेशाम्बिकाभ्यां नमः वाहि सर्वेभ्यो देवाहि सर्वेभ्यो देवेभ्यो अक्षतानि समर्पयामि। ओम गंधद्वारा करी कामोपवेश्यं गंधं समर्पयामि। ओम कुंकुमं कांतितं दिव्यं कामनीकां समं कुंकुमेनार्चिते देव गृहाण परमेश्वरः। शुभ सुनाई दे रहा, शुभ सुनाई दे रहा। ओम अबीरं च गुलालं च शोभाचन्दनं च वीरेणार्चिते देव गृहाण विघ्नेश्वरः। बाएं हाथ पर। हाँ, पाँच का। सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम्। श्री अम्बिकायै नमः। सिन्दूरं समर्पयामि।